कर्मणि दीर्घः इति सूत्रेण दीर्घैकादेशे कर्तव्ये दीर्घैकादेशे कर्तव्ये शुद्धित इति रूपं जातम्। अनन्तरम् अतिय इति सूत्रेण ये प्रत्यय सति तद्वितीयेषु जामादेः इति सूत्रेण आदौ वृद्धौ सत्यां सौद्युति इति प्रयोग इति रूपं भवति। यदि तत्र समर्थानां इति पदं सूत्रे न स्यात् तदा सावृद्धि इति भवन्तः जानन्त्येव सावृद्धि इति प्रयोगः भविष्यति। यतो हि सु उत्थित इयम् इत्यत्र सर्वप्रथमम् इयप्रत्ययः जातः तर्हि अत्र संहितोद्देशकं कार्यम् अकस्मणि दीर्घः आसीत् तन् अस्माभिः न क्रियते। यतो हि समर्थानम् इदं पदं नास्ति तस्मिन् पदेन किम् समर्थानां प्रथमादौ इत्यत्र सामर्थ्यं पदं नास्ति। यदि पूर्वं मां कृतवान् आम् तत् सर्वप्रथमं संहितोद्देशकं कार्यं कर्तव्यम् अनन्तरं तत् तत् विधिसूत्रद्वारा प्रत्ययः भवन्ति। सौ उत्थित इति जातम् अनन्तरं केचोय वायवा इति सूत्रेण आवादेशति सा उत्थिति इति अनिष्टरूपापत्ति तदर्थम् अस्माभिः सामर्थ्यं पदम् अवश्यमेव सूत्रे देयम्। कृत्सन्धिकारकविशिष्टत्वात् तेन अत्र सर्वप्रथमं सवर्णदीर्घः भविष्यति अनन्तरं ये प्रत्ययो भविष्यति। धन्यवादः। अद्य सभायाम् अहं समाप्त पुनरादत्तदोषमादय किञ्चित् वक्तुमिह यदि त्रिटायाः शिवदेशङ्कव्यः ज्ञापनीयश्च। अत्र न्यायसिद्धान्तमुक्तावलीकारेण प्रथममेव चूडामणिकृतविदुर्बलैः कृतवासुकिः भवो भूत भव्याय लीलाताण्डवपण्डितः इत्याकारकं मङ्गलाचरणं कृतमस्ति। एतद् मङ्गलाचरणस्य कर्तव्यता शिष्टाचारनुमितश्रुत्या एव ज्ञायते। अत्र मङ्गलाचरणे समाप्तपुनरातत्वं नाम काव्यदोषो वर्तते। का कः समाप्तपुनरातत्वदोषः इति चेत् उच्यते विशेषणान्वयेन शान्ताकाङ्क्षस्य विशेष्यवाचकपदस्य विशेषणान्तरान्वयार्थं पुनरनुसन्धानं समाप्तपुनरातत्वं काव्यदोषः। यथा अत्र मङ्गले चूडामणिकृतविदुर्बलैः कृतपाशुकिः भवो भव्याय भवतु इत्यनेन एव अत्र आकाङ्क्षा शान्ता जाता। तर्हि किमर्थम् अत्र पुनः लीलाताण्डवपण्डितः इत्याकारकपदस्य प्रयोगः क्रियते इति चेत् उच्यते अत्र लीलाताण्डवपण्डितः इत्येव विशेषवाचकं पदं वर्तते किन्तु इति न सम्यक्। कथम् इति चेत् कोऽपि विशेषणं वाचकपदं स्यात् कोऽपि विशेषवाचकं पदं स्यात् इत्येव नियमं वर्तते चेत् नीलोत्पलम् इतिवत् उत्पलनीलम् एतावदपि एतावता अपि प्रयोगः भविष्यति। तर्हि विशेषणं प्रथमानिर्दिष्टं समास उपसर्जनं प्रथमान्तं द्वयमेव अस्ति उत्पलमपि प्रथमान्तं वर्तते नीलमपि आम् अग्रे वदामि। यदि अत्र द्वयमपि प्रथमान्तं वर्तते उपसर्जनं प्राक् प्रयोजनम् अत्र उपसर्जनसंज्ञा द्वयस्यैव भवितुम् अर्हति। तर्हि किमर्थं नीलस्य एव प्रयोगः इति चेत् उच्यते जाति तद्भिन्न प्रवृत्तिनिमित्तकशब्दानां मध्ये जातिप्रवृत्तिनिमित्तकशब्दः एव विशेषवाचकः इति चेत् अत्र भवशब्दः जाति वर्तते इति प्रश्नः जायते। भवतं कथं जाति भवतु एक एव शिवस्य एकं शरीरं कथं जाति इति चेत् कथ्यते कल्पभेदात् स जाति वर्तते। यद्यपि एकमेव शरीरं वर्तते किन्तु कल्पभेदात् स भवतं जाति वर्तते। अत एव अत्र लीलाताण्डवपण्डितः इत्येवं विशेषवाचकं पदं वर्तते इत्येवं विशेषणवाचकं पदं वर्तते भवो भव्याय भवतु। आकाशत्वं न जातिः शान्ताकक्षं भव्याय भवतु भवः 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 इत्येव भवः इत्येव इत्यनेन अन्वयेन शान्तं जातम् इति चेत् कथ्यते
चूडामणि कृत विदुर्बलीकृत वासुकिः इत्यनेन एव अत्र भवः भव्याय भवतु इत्यनेन एव आकांक्षा शान्ता न भवति। किमर्थम् अत्र शिवेन यद् यद् श्रृङ्गारं कृतमस्ति तत् किमर्थं विदो किमिति चूडामणि करणं किमर्थं वा वासुकिर्बलैकरम् इति आकांक्षा भवति एव। अत एव लीलाताण्डव पण्डितः उत्थाप्याकांक्षा यथा चलन्ति शशि न यथा वयं वदामि यत् पुत्रं तर्हि अवश्यं प्रश्नं जायते कस्य पुत्रम् एतादृशी आकाङ्क्षा उत्थाप्य आकाङ्क्षा अस्ति एवम् उत्थिताकाङ्क्षा यथा महाराज एतत् उत्थाप्य आकाङ्क्षा वर्तते पुत्रः उत्थाप्य उत्थाप्य आकाङ्क्षा पुत्रः आम् आम् उत्थिताकाङ्क्षा वर्तते उत्थिताकाङ्क्षा अत्रापि उत्थिताकाङ्क्षा एव वर्तते उत्थाप्य आकाङ्क्षा नास्ति। यथा विदुः किमिति चूडामणिकरणं किमर्थं वा वासुकिर्वलयीकरणम् इत्यनेन शान्ताकाङ्क्षा न भवति। अत एव लीलाताण्डवपण्डितः इत्येतत् पदेन पदं प्रयोज्यैव पश्चादेव अत्र भवः भव्याय भवतु इत्यनेन अन्वयेन आकाङ्क्षा शान्ता भवति। अत एव लीलाताण्डवपण्डितः अत्र दोषदोषेभ्यः कारणं जातम् अचूडामणिश्चूडामणिवत् सम्पद्यत इति चूडामणि कृतः चूडामणि कृत विदुर् येन चूडामणि कृतविदुः अवलयं वलयवत् सम्पद्यत इति वलयीकृतः वलयीकृतः वासुकिर्येन स वलयीकृत वासुकिः लीलया ताण्डवं नृत्यं तत्र पण्डितः अभिज्ञः इति लीलाताण्डवपण्डितः इति नाम